नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् षोडश सर्गः। हेमन्तवर्णनम्। वसतस्तस्य तु सुखं राघवस्य महात्मनः शरद्व्यपाये हेमन्तः ऋतुरिष्टप्रवर्तते। स कदाचित् प्रभातायां शर्वर्यां रघुनन्दनः प्रययावभिषेकार्थं रम्यां गोदावरीं नदीं प्रह्वकलशहस्तस्थं सीतया सह वीर्यवान् पृष्ठतोऽनुव्रजन् भ्राता सौमित्रिर्इदमब्रवीत्। अयं स कालसम्प्राप्तः प्रियो यस्ते प्रियं वद अलङ्कृत इवाबाधि येन संवत्सरः शुभः नीहारपरुषो लोकः पृथिवी सस्यशालिनी जलान्यनुपभोग्यानि सुभगो हव्यवाहनः नवाग्रयणपूजाभिः अभ्यर्च्य पितृदेवताः कृताग्रयणकाले सन्तो विगतकल्मषाः प्राज्यकामा जनपदाः सम्पन्नतरघोरसाः विचरन्ति महीपालाः यात्रास्ता विजिगीषवः सेवमाने दृढं सूर्ये दिशमन्तकसेविता विहीनतिलकेव स्त्री नोत्तरा दिक्प्रकाशते प्रकृत्या हिमकोशाढ्यः दूरसूर्यच्च साम्प्रतं यथार्थनामासु व्यक्तं हिमवान् गिरिः अत्यन्तसुखसञ्चाराः मध्याह्ने स्पर्शतः सुखाः दिवसा सुभगादित्याः छायासलिलदुर्भगाः मृदुसूर्यासनीहाराः पटुशीता समारुताः शून्यारण्या हिमद्वस्ता दिवसा भान्ति साम्प्रतम् निवृत्ताकाशशयनाः पुष्यनीता हिमारुणाः शीता वृद्धतरायामाः त्रियामायान्ति साम्प्रतं रविसङ्क्रान्तसौभाग्यः तुषारावृतमण्डलः निःश्वासान्त इवादर्शः चन्द्रमा न प्रकाशते ज्योत्स्ना तुषारमलिना पौर्णमास्यां न राजते सीतेव चातपश्याम लक्ष्यते न तु शोभते प्रकृत्या शीतलस्पर्शः हिमविद्दच्च साम्प्रतं प्रवादि पश्चिमो वायुः काले द्विगुणशीतलः बाष्पच्छन्नान्यरण्यानि यावगोधूमवन्ति च शोभन्ते व्युदिते सूर्ये नदद्भिक्रौञ्च सारसैः गर्जूरपुष्पाकृतिभिः शिरोभिः पूर्णतण्डुलैः शोभन्ते किञ्चिदानम्राः शालय कनकप्रभाः मयूगैरुपसर्पद्भिः हिमनीहारसंवृतैः दूरमभ्युदितः सूर्यः शशाङ्क इव लक्ष्यते अग्राह्य वीर्यपूर्वाह्ने मध्याह्ने स्पर्शतः सुखः संरक्त किञ्चिता पाण्डुः आतपः शोभदेक्षितम् अवश्याय निपातेन किञ्चित् प्रक्लिन्नशाद्वला वनानां शोभते भूमिः निविष्टतरुणातपा स्पृशंस्तु विपुलं शीतम् उदकं द्विरतः सुखम् अत्यन्ततृषितो वन्यः प्रतिसंहरते करम् एते हि समुपासीनाः विहगा जलचारिणः नावगाहन्ति सलिलम् अप्रगल्पा इवाहवम् अवश्याय तमो नद्दां निहारतमसावृताः प्रसुप्ता इव लक्ष्यन्ते विपुष्पावनराजयः बाष्पसञ्चन्नसलिलाः हृदविज्ञेयसारसाः हिमार्द्रवालुकैस्तारैः सरितो बान्धि साम्प्रतम् दुषारपदनाच्चैव
मृदुद्वाद् भास्करस्य च शैत्यादगाक्रस्तमपि प्रायेण रसवज्जलं जराजर्जरितैः पद्मैः शीर्णकेसरकर्णिकैः नालशेषैर्हिमद्वस्तैः न बान्धि कमलाकराः अस्मिंस्तु पुरुषौ व्याघ्रः काले दुःखसमन्वितः तपश्चरति धर्मात्मा त्वद्भक्त्या भरतः पुरे त्यक्त्वा राज्यं च मानं च भोगां च विविधान् बहून् तपस्वी नियताहारः शेते शीते महीतले सोऽपि वेलामिमां नूनम् अभिषेकार्थमुद्यतः वृतप्रकृतिभिर्नित्यं प्रयाति सरयूं नदीम् अत्यन्तसुखसंवृद्धः सुकुमारसुकोचितः कथं वपररात्रेषु सरयूमवगाहते पद्मपत्रे क्षणो वीरः श्यामो निर्धरो महान् धर्मज्ञ सत्यवादी च कृनिषेधो जितेन्द्रियः प्रियाभिभाषी मधुरः दीर्घबाहुररिन्दमः सन्त्यज्य विविधान् भोगान् आर्यं सर्वात्मनाश्रितः जितस्वर्गस्तव भ्रात्रा भरतेन महात्मना वनस्तमपि तापस्ये यस्त्वामनुविधीयते न पित्र्यम् अनुवर्तन्ते मातृकं द्विपदा इति ख्यातो लोकप्रवादोऽयं भरतेनान्यथा कृतः भर्ता दशरथो यस्याः साधुश्च भरतः सुतः कथं न साम्बा कैकेयी तादृशी क्रूरदर्शिनी इत्येवं लक्ष्मणे वाक्यं स्नेहाद् ब्रुवति धार्मिके परिवादं जनन्यास्तम् असहन् राघवो ब्रवीन् न तेऽम्बा मध्यमाताद गर्हितव्या कथञ्चन तामे वेक्ष्वागुणातस्य भरतस्य कथां कुरु निश्चिताभिः मे बुद्धिः वनवासे दृढव्रता भरतस्नेहसन्तप्ता बालिशी क्रियते पुनः संस्मरां यस्य वाक्यानि प्रियाणि मधुराणि च हृत्यान्यमृतकल्पानि मनः प्रह्लादनानि च कदान्वहं समेक्ष्यामि भरतेन महात्मना शत्रुघ्नेन च वीरेण त्वया च रघुनन्दन इत्येवं विलपन्स्तत्र प्राप्य गोदावरीं नदीं चक्रेऽभिषेकं काकुत्स्थः सानुजः सह सीतयां तर्पयित्वा दसलिलैः ते पितॄन् दैवतानि च स्तुवन्ति स्मोदितं सूर्यं देवता च समाहिताः कृताभिषेकः सरराजरामः सीता द्वितीयः सह लक्ष्मणेन कृताभिषेको गिरिराजपुत्र्या रुद्रः स नन्दी भगवानिवेशः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे हेमन्तवर्णनं नाम षोडशः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।